जगतामधीशं चिदं स्वरूपं शरणैकनाथं श्रीनीलगोत्राधिपति वरेण्य सुरेन्द्रवन्यं प्रणतोऽस्मि नित्यं। शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुभक्षणं सहारवक्षस्थलकौस्तुभास्त्रियं नमामि विष्णु शिरसाश्चतुर्भुजम्। ॐ हरेः ॐ नेमाधोमत्पिन्मामानः मा जीवः वस्मै यजमानाय धेहि। ईड्यश्च सीवन्यश्च वाज। हरि बोला, हरि हरि बोला, हरि हरि बोला। ओणं प्रणवानस्य वेते दधातु एता ओमस्सुभगा विस्मरो पाविप्रख्योभिस्रायो माना उदात्यैः ऋस्पा सती कवस्पा सम्भामाना वारो देवी क्षत्रायोणा भावं।